श्रीभगवानुवाच मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकाल्लोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकाल्लोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकाल्लोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकाल्लोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकाल्लोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकाल्लोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकाल्लोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकाल्लोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकाल्लोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकाल्लोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं
लोकालोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकालोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकालोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकालोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकालोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकालोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकालोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकालोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकालोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकालोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकालोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान् वानुश्रुतानथ
उद्यत्सीदत् कर्मतन्त्रं स्मृतिस्तदनुशाम्यति